वाचो वेगं मनसः क्रोधवेगं जिह्वावेगम् उदरोपस्थवेगम् एतान् वेगान् यो विषहेत धीरः सर्वामपि मां पृथिवीं स शिष्यात्। अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसङ्गश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति। उत्साहान्निश्चयात् धैर्यात् तत्तत् कर्म प्रवर्तनात् सङ्गत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति। ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम्। कृष्णेति यस्य किरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशं शुश्रूषया भजनविघ्नमनन्यमन्य निन्दादिशून्यरदमीप्सितसङ्गलब्ध्या। दृष्टैः स्वभावजनितैर्वपुषश्च दोषैर्न प्राकृतत्वमिह भक्तजनस्य पश्येत् गङ्गाम्भसां न खलु बुद्बुदफेनपङ्कैर्ब्रह्मद्रवत्वमपगच्छति नीरधर्मैः। स्यात् कृष्णनामचरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य न रोचिकानु किन्त्वादरादनुदिनं खलु सैव जुष्टा स्वाद्विक्रमाद्भवति तद्गदमूलहन्त्री। तन्नामरूपचरितादिसुकीर्तनानु स्मृत्योः क्रमेण रसनामनसि नियोज्य तिष्ठन् व्रजेतदनुरागिजनानुगामी कालं नयेदखिलमित्युपदेशसारम्। वैकुण्ठाज्जनितो वरा मधुपुरी तत्रापि रासोत्सवाद् वृन्दारण्यमुदारपाणिरमणात् तत्रापि गोवर्धनः राधाकुण्डमिहापि गोकुलपतेः प्रेमामृताप्लावनात् कुर्यादस्य विराजतो गिरितटे सेवां विवेकीनकः। कर्मिभ्यः परितो हरेः प्रियतया व्यक्तिं युयुर्ज्ञानिनस्तेभ्यो ज्ञानविमुक्तभक्तिपरमाः प्रेमैकनिष्ठास्ततः तेभ्यस्ताः पशुपालपङ्कजदृशस्ताभ्योऽपि साराधिका प्रेष्ठा तद्विदेयं तदीयसरसि त्वां नाश्रयेत् कः कृती। कृष्णस्योच्चैः प्रणयवसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्ताद्रगेव व्यधायि यत्प्रेष्ठैरप्यलमसुलभं किं पुनर्भक्तिभाजां तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति।